हरे ओम आशो शेषान भृख भोन भीम घना घन शोभनश्चरे खणे नाम संक्रंदनो निमिख एक वीर शतघो सेना अजयत्सा कमेन्द्र संक्रंदने ुत्कारेण दुश्यवनेन दृष्णो न तदेन्द्रेण जायत तत्सहद्वञ्जोदो नर एको हस्तेन वृष्ण स एको हस्तैः स नेखङ्गेभिर्वशे सगो सृष्टा स युद्ध इन्द्रो गणेन सगो सृष्ट चित्सोम पापाहुषर्जुग्रधन्वा प्रदेता भीरस्त बृहस्पते परिदेया रथे न रक्षो मित्र अपवादमानः प्रभञ्जन्त सेनाः प्रमृणो जोधा जयन्नस्माकमे यमिता रथानाम् बलविज्ञायस्तवीरः प्रवीरः सहस्वान्वाजे सहमान उग्रः अभिवीरो अभिसत्त्वा सहो जायत्रमिन्द्ररथम तिष्ठ गोविद गोत्रभेदं गोभेदं वज्रवाहुञ्जयन्त मध्म प्रमृण तमोजस इमघो सजाता अनुवेलयध्वमिन्द्रघो सखायो अनुसघो रवध्वम् अभिगोत्राणि सहसा गाहमानो दयो वेरः शतमन्यरिन्द्रः दुश्चवनः प्रेतना खाडयुद्योऽस्माकघो सेना अवतु प्रयुत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतेनाञ्जयन्तेनां मरुतो जन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञः आदित्यानां मरुता भूषर्द उग्रम् महामनसां भुवनक्षवानां गोघो देवानां जयता मोदस्थात उद्धरेखय मघवन्नायुधान्युत्थत्वनां मामकानां मना घोषे उद्भृत्र हन्वाजिनां वाजिनान्युद्रथानाञ्जयताञ्जन्तो गोकाः अस्माकमिन्द्रः संमृते खुद्वजे क्वस्माकञ्जाखवस्ता जयन्तो अस्माकं वेरा उत्तरे भवन्त्वस्मात् ओ देवा अवता प्रतिलो भयन्ते गृहाणङ्गान्यप्ये परे अभिप्रेः निर्दहृत्सोषो कैरन्धेन मित्रास्तमसा सचन्द्राम् अवसृष्टा परापतशरुभ्ये ब्रह्म स घोषिते गच्छा मित्रान् प्रपद्य स्वमामेखान् कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तो बाहवो न दृख्या जथा सथ असौ जासेना मरुतः परेखामभ्येते न ओजसा स्पर्धमान ताङ्गो हततमसा पव्रतेन जथामि अन्यो
जानन्न जत्रवाणाः सम्पतन्ते कुमारविशिखः इव तन्न इन्द्रो बृहस्पतिरदिते शर्मजक्षतो विश्वाः शर्मजक्षतो मर्माणि ते वर्मणाच्छादया मे सोमस्वारा